भो दक्षा, एतत् किं करोषि? अहं तु भगवद्गीतायाः श्लोकान् पठामि। किमेवं? किं भवान् न जानासि यत् भगवद्गीता तु उत्तमा अस्ति? आमां, मया पठितव्यं यत् भगवद्गीता तु श्रीकृष्णस्य वाणी अस्ति। एतत् तु सत्यम्। भगवद्गीतायाः श्लोकाः ज्ञानवर्धकाः पवित्राः च। किं भवती जानासि यत् एषा भगवद्गीता कति वर्षाः पूर्वं कथिता? जानाम्यहम्। एषा 5,000 वर्षाः पूर्वं कुरुक्षेत्रे श्रीकृष्णेन अर्जुनं प्रति कथिता। आम्, तदा च सर्वे जनाः संस्कृतं ज्ञातवन्तः, परन्तु अद्यत्वे तु संस्कृतम् अति अल्पाः जनाः वदन्ति। किं भवान् जानासि संस्कृतस्य श्लोकैः अस्माकं देहे अद्भुतकम्पनानि जायन्ते, शरीराय लाभं च कुर्वन्ति एतानि कम्पनानि। आम्, संस्कृतेन अस्माकं स्वास्थ्यम् अपि कुशलं भवति। अस्माभिः सदैव संस्कृतशिक्षणस्य प्रयासं करणीयम्। आम्, संस्कृतेन एव संस्कृतिः धार्यते। अतः जयतु संस्कृतं, वदतु संस्कृतं। धन्यवादः।